ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु ठः ठः।
ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः।
ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः।
ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः।
ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववस्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः।
ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः। ॐ ऐं क्लीं ग्लौं अश्वारूढां सर्ववश्यवाराह्यै मम सर्ववश्यं कुरु कुरु ठः ठः।